अभिवादये अहमस्मि नारायण दत्तमिश्रः। विश्व संस्कृत दिवसे सर्वेभ्यः संस्कृत प्रेमिभ्यः हार्दिक्यः शुभकामनाः सन्तु। संस्कृतं रक्षन्तु, रक्षा सूत्रे च बद्धाः संस्कृतम् आश्रयन्तु। तावदेतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे अत्र भवतीनां च स्वागतम्। आदौ प्रमुखाः वार्ताः। तिब्बत प्रदेशे नेपालदेशे च दुरापन्नेन जलविप्लवेन मृतकानां संख्या प्रवर्ध्य 92,300 सञ्जाता। 90,200 भारतीयान् समेत्य सार्धैकशत विलुप्तानां जनानाम् अन्वेषणपरं कार्यं तत्र सवेगमस्ति जायमानम्। नेपालदेशे साम्प्रतमपि अस्ति जलौघपरा सञ्चेतना। वित्तमन्त्रिपदासीना निर्मला सीतारामन्वर्या अद्य आरभ्य 6 दिवसीयायै संयुक्तराज्य अमेरिका देशीय यात्रायै प्रस्थिता स्यात्। असौ शिकागो, एश्वेले, न्यूयॉर्क नगराणां कुर्यात् यात्राम्। आर्थिक सहयोगस्य संवर्धनाय स्यात् तदीयः विशेषाग्रहः तत्र। बिहार प्रशासनेन स्वीकृता छात्राणां याचना। चतुर्थचरणवर्तिन्याः शिक्षकप्रवेशपरीक्षायाः एकस्मिन्नेव चरणे आयोजनस्य तावत् निर्णयः। छात्राणां विरोधपरम् उपवेशनम् अपि सहैव समाप्तम्। सम्पूर्णे देशे अद्य भगिनी भ्रातृगतप्रेम्णः प्रतीकस्य रक्षाबन्धनपर्वणः उल्लासः दृश्यमानः। राष्ट्रपतिपदासीनया द्रौपदी मुर्मुवर्यया देशवासिभ्यः रक्षाबन्धनस्य शुभकामनाः प्रदत्ताः। श्रावणी पूर्णिमावसरे अद्य विश्व संस्कृत दिवसः अपि सोल्लासम् आयोज्यमानः। महिला वर्गीया एशिया कप क्रिकेट प्रतियोगिता अद्य प्रभृति दुबई नगरे प्रारभ्यते। थाईलैंड हांगकांग देशयोः महिला क्रिकेट दलयोः मध्ये स्यात् तावत् अद्य प्रथमः संघट्टः। साम्प्रतं वार्ताः विस्तृतीकृताः। क्रीडागतः संवादः प्रधानमन्त्रिसहितः इत्याख्ये माई भारत इत्येतेन आयोजिते खेलो इंडिया संवाद इत्येतस्मिन् हि कार्यक्रमे साधारणाः क्रीडकाः ओलिम्पिक् प्रतियोगितायां गृहीतभागाः, तत्र पदकविजेतारः च क्रीडकाः अथ अन्ये 10,00,000 युवानः च सहभागं वहितवन्तः। प्रधानमन्त्री नरेन्द्र मोदी दृश्यश्रव्यपटलाश्रित सम्मेलनमाध्यमेन कार्यक्रमे सहभागं वहितवान्। 2 दिन बाद 29 अगस्त को नेशनल स्पोर्ट्स डे भी है। मैं आप सभी को, देश भर के युवाओं को और खेल जगत से जुड़े सभी साथियों को खेल दिवस की अग्रिम शुभकामनाएं देता हूं। ये दिन मां भारती की एक महान संतान मेजर ध्यानचंद जी को याद करने का भी अवसर होता है। प्रधानमन्त्रिणा इह उक्तं यत् भारतस्य क्रीडादृष्टिः केवलं पदकविजयं यावती एव सीमिता नास्ति, अपितु विकसितभारतस्य निर्माणे भारतस्य क्रीडाशक्तिं युवशक्तिं च संयोजयितुं महत्त्वपूर्णाभियानमात्रमपि इति। असौ ओलिम्पिक् क्रीडासु भारतस्य सहभागिताप्रवर्धनाय तावत् स्वकं विशेषम् आग्रहमपि प्रदर्शितवान्। नेपालदेशे दुरापन्नेन विनाशकारि जलविप्लवेन तत्र महती जनधनक्षतिः जाता। एतस्यां स्थित्यां भारतपक्षतः अनुक्रमं सहायताक्रमः जायमानः अस्ति। साहाय्यसामग्री संभृतायाः भारतीयवायुसेनायाः विमानानि नेपालदेशवासिनां सहायतार्थं प्राप्तानि सन्ति। भारतम् अनारतं नेपालप्रशासनसम्पर्के अस्ति, येन यथासमयं यथापेक्षं च समग्रसाहाय्यं जलविप्लवदुष्प्रभावितक्षेत्राणि यावत् सम्प्राप्तं स्यात् इति। अद्य श्रावणी पूर्णिमा अस्ति। एतस्मिन् हि दिवसविशेषे भारतीयसंस्कृत्यां रक्षाबन्धनम् अनुष्ठितं जायते। ध्यातव्यमस्ति यत् एतस्मिन्नेव विशिष्टे दिने शिक्षारम्भः अपि विशिष्य जायते स्म। एषा हि परम्परा साम्प्रतमपि बहुधा आदृता सती गुरुकुलादिषु दृष्टिपथम् आयाति एव।
परं सर्वतः अधिकध्यातव्यतथ्यमात्रमिदं यद् अद्य विश्वसंस्कृतदिवससमायोजनं जायते। तावदेतद्दिनम् आलक्ष्य निखिले देशे किं वा जगति एव विविधाः संस्कृतकार्यक्रमाः आयोजिताः भवन्ति। सद्यः एव तावत् संस्कृतस्य रक्षासूत्रस्वरूपं विशिष्य प्रख्यापितवान् केन्द्रीयसंस्कृतविश्वविद्यालयस्य कुलपतिः प्रोफेसर् श्रीनिवास वरखेडिवर्यः। उत्सवकाले अयं संस्कृतोत्सवः इति नाममात्रं। वस्तुतः प्राचीनकालादपि अस्माकम् इयं विद्योत्सवः प्रचलत्येव। अयं विद्याग्रहणकालः, विद्यारम्भकालः। अस्मिन् विद्यारम्भकाले यथा दीक्षासूत्रं स्वीक्रियते तथा परिवारेषु रक्षासूत्रमपि विधीयते। परिवाररक्षार्थं भ्रातुः करे सोदरी रक्षाबन्धनं करोति। एवञ्च रक्षाबन्धनमुखेन परिवारस्य बन्धनं भवति। दीक्षाबन्धनमुखेन समाजस्य बन्धनं भवति। एवञ्च समाजस्य परिवारस्य च संयोजनेन एतत् सूत्रमिव तिष्ठति। अधुना अस्माकं देशस्य अखण्डतायाः दीक्षासूत्रं रक्षासूत्रं च किमस्ति इत्युक्ते तत् संस्कृतमेव अस्ति। संस्कृतमेव अस्माकं दीक्षासूत्रं, संस्कृतमेव अस्माकं रक्षासूत्रम्। वस्तुतः संस्कृतदिवसस्य, संस्कृतसप्ताहस्य, संस्कृतोत्सवस्य किं वा संस्कृतसमुत्कर्षस्य कृते यानि अपि आयोजनानि जायन्ते तानि वस्तुतः संस्कृतश्रियः सर्वतः सर्वत्र हि समुन्नयनलक्ष्यमात्रं ध्यात्वा एव इति सद्यः एव संस्कृतोत्सवकार्यक्रमे केन्द्रीयसंस्कृतविश्वविद्यालयस्य शैक्षिकाधिष्ठाता प्रोफेसर् ललित त्रिपाठीवर्यः सारल्यं साह्वानं च स्पष्टीकृतवान्। संस्कृतस्य संरक्षणं नाम केवलं संस्कृतविद्यालयेषु, संस्कृतविश्वविद्यालयेषु संस्कृतस्य संरक्षणं नास्ति। यावत् पर्यन्तं संस्कृतम् अस्माकं राष्ट्रस्य मुख्यधारायां नागच्छति, यावत् पर्यन्तं सर्वेपि भारतीयाः नागरिकाः संस्कृतज्ञाः, संस्कृतविद्यावन्तश्च न भवन्ति, तावत् पर्यन्तम् अस्माकं संस्कृत साधना पूर्णा न भवति। अतः अस्माकं तादृशाः यत्नाः आचरणीयाः येन प्रत्येकमपि भारतीयः जनः यः न्यायाधीशरूपेण न्यायालये उपविशति सोऽपि संस्कृतविद्वान्, न्यायविद् सन् संस्कृतविद्वान् स्यात्। यः चिकित्सको वा भवति, पत्रकारो वा भवति, राजनेता वा भवति, अभियान्त्रिको वा भवति, सः सर्वोऽपि जनः संस्कृतज्ञः भवति। तावत् पर्यन्तम् अस्माभिः संस्कृतोत्सवः सम्माननीयः। नूनं श्रावणीपूर्णिमायाः वैशिष्ट्यं प्रवृद्धं भवति संस्कृतदिवससमायोजनस्यापि माध्यमेन। अद्य विश्वसंस्कृतदिवसावसरे तावत् निभालयन्तु संस्कृतवैशिष्ट्यख्यापकम् अस्मदीयसहयोगिन्या डॉ लता वसिष्ठेन विहितं लघुवृत्तविशेषं हि एतम्। अमृतम संस्कृतम मित्र सरसम सरलम वचः। यावदेव प्रतिष्ठा स्यात् भारतस्य महीतले, ज्ञानामृतमयी तावत् सेव्यते सुरभारती। भारतीय संस्कृत्यां श्रावणमासस्य पूर्णिमातिथिः शिक्षणारम्भदिवसत्वेन स्वीकृता अस्ति। अतः एतस्यामेव तिथौ आयोज्यमानं स्यात् संस्कृतदिनं किं वा विश्वसंस्कृतदिनम् अपि इति आधुनिकाः संस्कृतविज्ञाः गतशताब्द्यां सुनिश्चितवन्तः। ततः प्रभृति एव विश्वसंस्कृतदिनं भारतस्य प्राचीनज्ञानपरम्पराः प्रति सम्मानस्य, संरक्षणस्य च राष्ट्रियसङ्कल्पप्रतीकरूपेण परिगण्यते। संसारस्य प्राचीनतमासु भाषासु सुव्यवस्थिततमा हि संस्कृतभाषा इति प्रख्यायते। एतस्यां भाषायाम् अनन्ताः ज्ञानविज्ञानसम्बद्धाः ग्रन्थाः प्रणीताः सन्ति।
परिवर्तमानकाले अपि कृत्रिमबुद्धिमत्ता, सङ्गणकविज्ञानं, भाषाविज्ञानं च इत्येतेषु क्षेत्रेषु संस्कृतस्य उपयोगिताम् आधृत्य विश्वस्य विभिन्नेषु भागेषु अनुसन्धानं प्रवर्तते। संस्कृतग्रन्थानाम् अध्ययनाध्यापनार्थं न केवलम् अधिभारतं प्रसिद्धानि उत्कृष्टानि च संस्थानादीनि सन्ति, प्रत्युत संयुक्तराज्य अमेरिका, जर्मनी, ब्रिटेन्, फ्रांस्, इण्डोनेशिया इत्यादिषु देशेषु अपि संस्कृताध्ययनस्य पाठ्यक्रमाः सञ्चाल्यन्ते। स्वव्यापकप्रभावकारणात् भारतस्य लोकतन्त्रस्य मन्दिरात् आरभ्य देशस्य विविधेषु स्थलेषु संस्कृतभाषायाः अद्वितीयं स्थानं सर्वतः दृष्टिङ्गतं भवत्येव। सर्वत्र ज्ञानविज्ञानप्रवाहः स्यात्, संस्कृतं च निखिलमपि जगत् परोक्षापरोक्षतः सम्पोषयेत् इत्येव विश्व संस्कृत दिवसावसरे नः शुभकामनाः। भूतले भाति संस्कृतम्। लता वसिष्ठः, डीडी न्यूज़। वित्तमन्त्री पदासीना निर्मला सीतारामन्वर्या अद्य आरभ्य 6 दिवसीयायै संयुक्तराज्य अमेरिका देशीय यात्रायै तावत् अद्य नाम प्रस्थिता स्यात्। असौ शिकागो, एश्विले, न्यूयॉर्क नगराणां यात्रां कुर्यात्। तत्र असौ आर्थिकसहयोगस्य संवर्धनाय विशेषाग्रहमपि प्रदर्शयेत् इति अवधातव्यं तथ्यम्। बिहार प्रशासनेन तावत् छात्राणां याचना स्वीकृता अस्ति। तत्र चतुर्थचरणवर्तिन्याः शिक्षकप्रवेशपरीक्षायाः एकस्मिन्नेव चरणे आयोजनस्य निर्णयः गृहीतः अस्ति। एतस्मिन्नेव क्रमे छात्राणां विरोधपरम् उपवेशनम् अपि समाप्तं जातमस्ति। सम्पूर्णे देशे अद्य भगिनी भ्रातृगतप्रेम्णः प्रतीकस्य रक्षाबन्धनपर्वणः उल्लासः दृश्यमानः अस्ति। राष्ट्रपतिपदासीनया द्रौपदी मुर्मुवर्यया देशवासिभ्यः रक्षाबन्धनस्य शुभकामनाः प्रदत्ताः सन्ति। एतद्धि वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।